श्री गुरुभ्यो नमः हरिः ॐ सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 हरिः ॐ शृण्वन्तु विश्वे अमृतस्य पुत्राः आये धामानि दिव्यानि तस्थु वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् वर्णं तमसः परस्तात् तमेव विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते यनाय विद्यदेयनाय नान्यः पन्था विद्यदेयनाय नान्यः पन्था विद्यते वैवाजस्रवसः सर्ववेदसन्ददौ तस्य ह नचिकेता नाम पुत्र आस तगं ह कुमारगं सन्दं दक्षिणासु नियमानासु श्रद्धाविवेश सोमन्यत पीतोदकाजग्धतृणा दुग्धदोहानिरिन्द्रियाः अनन्दानाम ते लोकास्तां स गच्छति तादत् सहोवाच पितरं तत् कस्मै मां दास्यसीति द्वितीयं तृतीयं तगुं होवाच मृत्यवे त्वा ददामीति बहूनामेमि प्रथमो बहूनामेमि मध्यमः किगुं स्विद्यमस्य कर्तव्यं यन्मयाद्य करिष्यति अनुपाश्य यथा पूर्वे प्रतिपाश्य तथा परे सस्यमिव मर्त्यः पच्यते सस्यमिवाजायते पुनः वैश्वानरः प्रविशति अतिथिर्ब्राह्मणो गृहान् तस्यैतागुं शान्तिं कुर्वन्ति
हरवैव स्वतोदकम्। आशा प्रतीक्षे संगतं सुनृतांच इष्टापूर्ते पुत्रपशुगश्च सर्वान् एतद्वृङ्क्ते पुरुषस्याल्पमेधसो यस्यानश्नन् वसति ब्राह्मणो गृहे। तिस्रो रात्रिर्यदवात्सिर्गृहे मे अनश्नन् ब्रह्मन्नतिथिर्नमस्यः। नमस्तेस्तु ब्रह्मन् स्वस्ति मेस्तु तस्मात् प्रतित्रेन् वरान् वृणीष्व। शान्तसङ्कल्पः सुमना यथा स्याद् वीतमन्योर्गौतमो माभिमृत्यो तत्प्रसृष्टं माभि वेद प्रतीत एतत्रयाणां प्रथमं वरं वृणे। यथा पुरस्ताद् भविता प्रतीत औद्दालकीरारुणिर्मत्प्रसृष्टः सुखं रात्रिशैता वीतमन्यु त्वां ददृशिवान् मृत्युमुखात् प्रमुक्तम्। स्वर्गे लोकेन भयं किञ्च नास्ति न तत्र त्वं न जरया बिभेति उभे तीर्त्वाशनाया पिपासे शोकातिगो मोदते स्वर्गलोके। सत्त्वमग्निं स्वर्गमध्येषि मृत्यो प्रब्रूहित्तगुं श्रद्दधानाय मह्यं स्वर्गलोका अमृतत्वं भजन्ते एतद्वितीयेन वृणे वरेण। प्रतेब्रवीमि तदु मे निबोध स्वर्गमग्निं नचिकेतः प्रजानन् अनन्तलोकाप्तिमथो प्रतिष्ठां विद्धि तमेतं निहितं गुहायां। लोकादिमग्निं तमुवाच तस्मै या इष्टकायावतीर्वा यथा वा स चापि तत्प्रत्यवदद् यथोक्तम् अथास्य मृत्युः पुनरेवाह तुष्टः। तमाब्रवीत् प्रीयमानो महात्मा वरन्तवे हाद्य ददामि भूयः तवैव नाम्ना भवितायमग्निः शृङ्कां चे मामनेकरूपां गृहाण। तृणाचिकेतस्त्रिभिरेत्य सन्धिं त्रिकर्म कृत्तरति जन्म मृत्यु ब्रह्मजज्ञं देवमीड्यं विदित्वा निचाह्ये मां शान्तिमत्यन्तमेति। तृणाचिकेतस्त्रयमेतद्विदित्वा य एवं विद्वाग्निश्चिनुते नाचिकेतं स मृत्युपाशान् पुरतः प्रणोद्य शोकातिगो मोदते स्वर्गलोके। एष तेऽग्निर्नचिकेतः स्वर्ग्यो यमवृणीथा द्वितीयेन वरेण एतमग्निं तवैव प्रवक्षन्ति जनास तृतीयं वरं नचिकेतो वृणीष्व।
येयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येके नायमस्तीति चैके एतद् विद्यामनुशिष्टस्त्वयाहं वराणामेष वरस्तृतीयः। देवैरत्रापि विचिकित्सितं पुरा नहि सुविज्ञेयमनुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मां मोपरोत्सीरतिमाश्रिजैनम्। देवैरत्रापि विचिकित्सितं किल त्वञ्च मृत्यो यन्न सुविज्ञेयमाथ वक्ता चास्य तादृगण्यो न लभ्यो नान्यो वरस्तुल्य एतस्य कश्चित्। शतायुषः पुत्रपौत्रान् वृणीष्व बहून् पशून् हस्तिहिरण्यमश्वान् भूमेर्महदायतनं वृणीष्व स्वयं च जीव शरदो यावदिच्छसि। एतत्तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकां च महाभूमौ नचिकेतस्त्वमेधि कामानां त्वा कामभाजं करोमि। ये कामा दुर्लभा मर्त्यलोके सर्वान् कामा गच्छन्ततः प्रार्थयस्व। इमारामाः सरथाः सतूर्या न हीदृशा लम्भनीया मनुष्यैः आभिर्मत्प्रत्ताभिः परिजारयस्व। नचिकेतो मरणं मानुप्राक्षीः शोभावामर्तस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः। अपि सर्वं जीवितमल्पमेव तवैव वाहास्तव नृत्यगीते। न वित्तेन दर्पणीयो मनुष्यो लप्स्यामहे वित्तमद्राक्ष्मचेत्त्वा जीविष्यामो यावदेशिष्यसि त्वं वरस्तु मे वरणीयस्स एव। अजीर्यतामृतानामुपेत्य जीर्यन्मर्त्यक्वधस्थः प्रजानन् अभिध्यायन् वर्णरतिप्रमोदान् अतिदीर्घे जीविते को रमेत। यस्मिन्निदं विचिकित्सन्ति मृत्यो यत्साम्पराये महति ब्रूहिणस्तत् योऽयं वरो गूढमनुप्रविष्टो नान्यन्तस्मान्नचिकेता वृणीते इति प्रथमाध्याये प्रथमावल्ली।